रसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयं नमोऽस्तुत्यदुक्तैः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं निरच्यते। कियत् पर्यन्तम् अभवत्? वयं गतदिवसे यञ्ञोश्च इति सूत्रं पठितवन्तः, सत्यं? तावत्पर्यन्तम् आगतं खलु? एवं यञ्ञोश्च इति सूत्रं गोत्रे यौ यञ्ञौ तदन्तात् किं भवति? फक् प्रत्ययः भवति इति पठितवन्तः। तदनन्तरं पुनः अग्रिमं सूत्रमस्ति। अग्रिमं सूत्रम् अत्र दृश्यते। किं वदति? शरद्वत् छुनक एकवारं पश्यामः। शरद्वत् छुनक दर्भाद् भृगुवत्साग्रायणेषु इति सूत्रम्। तत्र शरद् छुनक दर्भात् भृगुवत्साग्रायणेषु शब्दत्रयम् उभयत्रापि शब्दत्रयं किमस्ति? एकं तु शरद्वत् इति शब्दः, शरद्वत् इति शब्दः, पुनः शुनकः इति शब्दः, पुनः दर्भः। तर्हि शब्दत्रयं शरद्वत् शुनकः दर्भः इति शब्दत्रयं। पुनः त्रीणि गोत्राणि तत्र उल्लिखितानि अग्रे। किं किम् अस्ति तत्र? गोत्रत्रयं तत्र अस्ति भृगु वत्स आग्रायण। भृगु वत्स आग्रायण। भृगु इति भार्गव गोत्रं भवति, वत्सः इति वात्स गोत्रं भवति। तदनन्तरम् आग्रायण इति अग्रायण इत्यस्मात् आग्रायण इति भवति। भृगोः गोत्रापत्यं भार्गवः इति अस्ति। अनन्तरं वत्सस्य गोत्रापत्यं वात्सः, अग्रायणस्य गोत्रापत्यम् आग्रायण। एते सर्वे प्रसिद्धानि गोत्राणि भवन्ति। तर्हि एते शरद्वत्, अनन्तरं शुनकः, दर्भः इत्यादयः भिन्नभिन्नगोत्रे जाताः सन्ति बहवः। एक एव शरद्वतः भार्गवगोत्रेऽपि स्यात्, अन्यगोत्रेऽपि स्यात्। तर्हि अत्र उच्यते यः शरद्वत् भार्गवगोत्रे जातः, भृगुगोत्रे जातः तस्मात्, अनन्तरं यः शुनकः नाम ऋषिः वत्सगोत्रे जातः शुनकः सः तस्मात्, अनन्तरम् आग्रायणगोत्रे जातः यः दर्भः तस्मात् च किं भवति? तेषां गोत्रस्थ अग्रे तेषां गोत्रवाच्ये फक् प्रत्ययः भवति इति। अर्थात् भार्गवः शरद्वत्, वात्सः शुनकः, आग्रायणः दर्भः, तेषां गोत्रापत्ये किं भवति इति? गोत्रे फक् प्रत्ययः भवति इति। फक् प्रत्यय विधायकं सूत्रमेतत्। अत्र फक् इति प्रत्ययः अनुवर्तते यञ्जोः इति तत् पूर्वतनसूत्रे आगतं तत्। तदनन्तरं पुनः अत्र वस्तुतः बिदादिगणः शब्दः अपि अस्ति। तत्र द्वौ शब्दौ प्रथमौ तद् बिदादिगणेऽपि अस्ति। पश्यामः तदा वयम् अग्रे बिदादिगणस्य विषये यदा चर्चा भवति तदा वयं पश्यामः। तत्र एवमस्ति फक् प्रत्यय विधायकं सूत्रमेतत्। तर्हि पूर्वतनप्रातिपदिकत्रयं शरद्वत् शुनक दर्भ इति प्रातिपदिकत्रयं तेभ्यः प्रातिपदिकेभ्यः कस्मिन् गोत्रे इति तेषां कस्मिन् अर्थे? भार्गवः इत्यर्थे। तदनन्तरं पुनः किं भार्गवः इत्यर्थे, वात्स इत्यर्थे, अनन्तरम् आग्रायण इत्यर्थे। तत्र एतेभ्यः इत्यर्थे
एतेभ्यः शब्देभ्यः फक् प्रत्ययः भवति यथासङ्ख्यम् अनुदेशः समानम् इति तत्र परिभाषा प्रवर्तते शरद्वत् शुनक गर्भ भृगु वत्स आग्रायण यदा गोत्रस्थ इति वाच्यं भवति चेत् मूलगोत्रं तेषां तद् परन्तु तदनन्तरम् एतेषां गोत्रं यदा आरब्धं तदा एतेषां गोत्रम् इति नडादिभ्यः फक् इति सूत्रात् फक् इति शब्दस्य अनुवृत्तिः भवति अनन्तरं यदा तत्र वयम् अत इञ् इत्यादि सूत्रं वयं पठितवन्तः गर्गादिभ्यो अन्य इत्यादि तेन तस्य अपवादः अस्ति एषः अन्ययोः अपवादः इति तत्र उक्तम् आद्यौ भिदादि इत्युक्ते आद्यौ द्वौ भिदादिगणेपि अस्ति परन्तु तदस्ति चेदपि तत्र किञ्चित् अपवादरूपेण अत्र आद्यौ द्वौ भिदादि इति शरद्वत् अनन्तरं शुनक इति आद्यौ द्वौ भिदादि यदा भिदादिगणे तद् पुनः तस्मिन् प्रयोजनं किमस्ति इति वयं यदा अनृष्य अनन्तर्ये भिदादिभ्यो अन्य इति सूत्रम् अग्रे आगच्छति तस्मिन् सन्दर्भे वयं तस्मिन् विषये चर्चां कुर्मः अनृष्य आनन्तर्यो भिदादिभ्यो अन्य इति सूत्रं भवति तस्मिन् विषये तत्र चर्चां कुर्मः इदानीम् एतस्य उदाहरणानि वयं पश्यामः एतस्य सूत्रस्य शारद्वतायनोः इति शारद्वतायनो भार्गवः चेत् शारद्वतो अन्यः शारद्वतः अन्यः शारद्वतायनः भार्गवः चेत् भृगुकुले जातः सः शारद्वतः तस्य गोत्रापत्यम् इत्यर्थे शारद्वतायनः इति शब्दः तस्मात् प्रातिपदिकमस्ति शारद्वत इति प्रातिपदिकम् शारद्वतः शरद्वतः पौत्रः इत्यर्थः शारद्वतायनः शरद्वतः पौत्रः शरद्वतः गोत्रापत्यम् इत्यर्थे अनेन सूत्रेण फक् प्रत्ययः भवति शरद्वतः पौत्रः इत्यर्थे तत्र किं भवति फक् प्रत्ययः भवति फक् प्रत्ययः भूत्वा तत्र किं भवति फक् प्रत्ययस्य आयनादेशः शरद्वत् फक् ककारस्य इत्लोपः शरद्वत् फ अनन्तरं कित् अस्ति ककारः इत् कित् अस्ति इति कृत्वा आदिवृद्धि कित् अस्ति इति कृत्वा आदिवृद्धि तर्हि शारद्वत इति भवति शारद्वत आयन आयन इति फ इत्यस्य आयनयनीय इति सूत्रेण आयनादेशः शारद्वत आयन शारद्वतायन इति यस्य इति च इति अकारलोपः शारद्वत आयन शारद्वतायन इति शब्दः शारद्वतायनः भार्गवः यदि अयं शरद्वतः किमस्ति चेत् शरद्वत् इति यः अस्ति सः यदि भार्गवगोत्रे नास्ति सः तर्हि तस्य प्रक्रिया भिन्ना भवति तस्य भिन्ना प्रक्रिया तत्र तु किं भवति अन्यप्रत्ययः भवति तत्र गर्गादि तत्र केन सूत्रेण तत्र पूर्वमुक्तम् अयं अन्यप्रत्ययः भवति भिदादिभ्यो अन्य इति भवति भिदादिभ्यो अन्य इति सूत्रेण अन्यप्रत्ययः भिदादिगणे अस्ति इति उक्तं खलु भिदादिगणे आद्यो भिदादि इति उक्तम् अर्थात् शरद्वत् इति शब्दः भिदादिगणेभ्यः अस्ति तर्हि तत्र किं भवति भिदादिभ्यो अग्रिमसूत्रेण तत्र भिदादिभ्यो अन्य इति सूत्रेण अन्यप्रत्ययः भूत्वा तत्र किं भवति शारद्वतः इति रूपं भवति अन्यप्रत्ययः भवति चेत् शरद्वतः अपत्यम् इत्यर्थे गोत्रापत्यम् इत्यर्थे अन्यप्रत्ययः अकारः आदिवृद्धि ञकारः इत्यस्ति खलु तद्धितेष्वचामादेः आदिवृद्धि तर्हि तत्र शारद्वत यस्य इति च इति अकारलोपः शारद्वतः इति भवति शारद्वतो अन्यः इति शारद्वतो अन्यः तर्हि रूपद्वयं भवति तत्र रूपद्वयं भवति एकं तु यदि भार्गवगोत्रे भार्गववंशे जातः शरद्वतः गोत्रापत्यमित्यर्थे शारद्वतायनः अन्यः अस्ति चेत् इतरः भार्गवे इतरः अस्ति चेत् शारद्वतः अन्यः इति
एवमेवं वत्सस्य कुले जातः शुनको नाम ऋषिः तस्य गोत्रापत्यम् इत्यर्थे शौनकायनः इति शब्दः। शौनकायनः शौनकायनः शुनकस्य गोत्रापत्यम् शुनकस्य गोत्रापत्यम् शुनकस्य गोत्रापत्यम् इत्यर्थे शुनकस्य गोत्रापत्यम् इत्यर्थे किं भवति? शुनकः सः वात्स्यः अर्थात् वत्सकुले जातः शुनकः सः शुनकः वत्स वंशजः अस्ति। तर्हि तस्य शुनकस्य पौत्रः इत्यर्थे फक् प्रत्ययः शुनक फ पूर्ववत् प्रक्रिया करणीया। मम भवतां पुरतः किञ्चित् कोऽपि छात्रः यतः प्रक्रियाः यदि किञ्चित् प्रेषयन्ति गणे तर्हि अन्येषामपि लाभाय भवति इति आख्याः अपि उक्तवान्, परन्तु तस्यापि प्रतिक्रिया तु न दृष्टा मया। पुनरेकवारम् अद्य निवेदयामि। शौनकायनो वात्स्यश्चेदिति वात्स्य शुनकाफ आयनादेशः आदिवृद्धि शौनक आयन यस्यति चेत् अकारलोपे शौनकायनः इति अकारान्त उल्लिखशब्दः शौनकायनः। अत्रापि एवमेवम् अस्ति। यदि सः शुनकः सः वात्स्यगोत्रे नास्ति, वत्सगणे वत्सकुलोत्पन्नः नास्ति चेत् तस्मात् एवं फक् प्रत्ययः न भवति, तस्मात् अन्यप्रत्ययः भवति। शौनको अन्यः, तत्रापि भिदादिभ्यो अन्य इति सूत्रेण अन्यप्रत्ययः भवति। शुनक अ आदिवृद्धि शौनक अ यस्यति च इति अकारलोपः शौनक इति शब्दः भवति। शौनकः इति भवति। दार्भायणः इति समानं रूपं। सः अग्रायणगोत्रः अस्ति। अग्रायणगोत्रे जातः अग्रायणवंशे जातः दर्भः इति कश्चन। दर्भस्य अपत्यं गोत्रापत्यम् इत्यर्थे फक् प्रत्ययः दर्भ फ आयनादेशः आदिवृद्धि। तर्हि दार्भ आयन दार्भायन नकारस्य नत्वं भवति। तत्र ऋकार रेफः अस्ति इति कृत्वा तत्र मध्ये रेफः अस्ति इति कृत्वा दार्भ इति अस्ति खलु, रेफः अस्ति इति कृत्वा अट्कुपाङ्गं व्यवायेपि इति तत्र नत्वं भवति। तेन तत्र दार्भायणः इति भवति। दार्भायणः इति तत्र भवति। तर्हि एवमेवं तत्रापि एवमेवं तत्र यदि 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 सः दर्भः अग्रायणगोत्रः नास्ति इति चिन्तयतु पूर्ववत्, तर्हि तस्य रूपं भवति दार्भिः। सः अग्रायणः न, तर्हि दार्भिः। दर्भ अकारान्तशब्दः अत्र भिदादिगणविषयः नास्ति। भिदादिगणे तु पूर्वोक्तशब्दद्वयमेव अस्ति, शरद्वत् अनन्तरं शुनकः इति। दर्भशब्दः तु सामान्यशब्दः, तेन कारणेन तत्र दर्भशब्दात् अकारान्त अत इञ् इति सूत्रेण इञ् प्रत्ययः भवति। इञ् प्रत्ययः भवति चेत् दर्भ इञ् दर्भ इञ् इति भवति। दर्भ इञ् आदिवृद्धि दार्भ इ यस्यति च इति अकारलोपः दार्भिः इति शब्दः। दार्भिः अन्यः इत्युक्ते अग्रायण इतरः। एवं शब्दत्रयं शारद्वतायनः शौनायकः शौनकायनः दार्भायणः इति रूपत्रयम्। यदि तत्र अयम् इतरगोत्रेषु जातः चेत् शारद्वतः शौनकः दार्भिः इति। शौनकः इति प्रसिद्ध ऋषिः अस्ति। भवतः शौनकस्य नाम तु इतः पूर्वमपि सर्वैः श्रुतं स्यात्। कश्चित् ऋषिः अग्रे ऋषीणां
तत्र अग्रे अग्रे गच्छामः। द्रोणपर्वतजीवन्तात् अन्यतरस्याम् इति अग्रिमं सूत्रम्। द्रोणपर्वतजीवन्तात् अन्यतरस्याम् इति अस्ति सूत्रम्। तत्र शब्दद्वयं, तत्र पदद्वयं, द्रोणपर्वतजीवन्तात् इति। द्रोणपर्वतजीवन्तात् इति तत्र पदत्रयमस्ति तस्मिन् वाक्ये। द्रोण पर्वत जीवन्त इति त्रयाणां नामानि। द्रोणः इति जानाति, पर्वतः इति पर्वतः, जीवन्तः इति कश्चन ऋषिः। एवम् एतेभ्यः त्रिभ्यः किं भवति, गोत्रापत्ये वाच्ये विकल्पेन तत्र फक् प्रत्ययः भवति। तत्र फक् प्रत्ययः अनुवर्तते। फक् प्रत्ययः तु अनुवर्तते। फक् प्रत्ययः तत्र नडादिभ्यः फक् इति सूत्रात् फक् प्रत्ययः अनुवर्तते। अन्यतरस्याम् इति तत्र दत्तम्। अन्यतरस्याम् इति उक्तमिति कारणेन तत्र विकल्पविधिः अस्ति। अत्र ऋषिवाचकशब्देभ्यः, एतेभ्यः ऋषिवाचकशब्देभ्यः विकल्पेन फक् प्रत्ययः भवति गोत्रापत्यमित्यर्थे। विशेषतया तत्र वक्तव्यम् अधिकं किमपि नास्ति। एते सर्वे अकारान्तशब्दाः, द्रोण पर्वत जीवन्त, तेन कारणेनैव अत इन् इति सूत्रस्य अपवादः एषः। तत्र ह्रस्व अकारान्तशब्देभ्यः इन् इति पूर्वम् उक्तमस्ति, तस्य अपवादरूपेण इदं सूत्रं द्रोण पर्वत जीवन्तात् अन्यतरस्याम् इति। एकैकं रूपम् एभ्यः गोत्रे फक् भास्यात्। द्रौणायणः इति रूपमस्ति, वैकल्पिकमस्ति विधि इति कृत्वा रूपद्वयं भवति। यदि फक् प्रत्ययः न भवति चेत् अत इन् इति सूत्रेण इञ् प्रत्ययः भवति इति रूपद्वयं भवति। द्रौणायणः द्रौणिः इति अस्ति। द्रौणायणः अनन्तरं द्रौणिः इति रूपद्वयं। द्रोण इति शब्दः, द्रोणः अग्रे द्रोणस्य गोत्रापत्यम्, द्रोणस्य गोत्रापत्यम् इत्यर्थे द्रोणशब्दात् द्रोणपर्वतजीवन्तात् अन्यतरस्याम् इति अनेन सूत्रेण फक् प्रत्ययः भवति। फक् प्रत्ययस्य आयनादेशः भवति। आदिवृद्धिः भवति। तर्हि किं भवति, द्रौण आयन इति भवति। द्रौण आयन इति स्थिते यस्य इति च इति अग्रिम द्रौण आयन यस्य इति च इति अकारलोपे द्रौणायन अट्कुप्पाङ्गणं व्यवायेपि इति सूत्रेण नकारस्य णत्वे द्रौणायणः इति रूपं भवति। द्रौणायणः इति द्रोणस्य गोत्रापत्यमित्यर्थे। यदि फक् प्रत्ययः अनेन सूत्रेण न भवति, विकल्पेन अस्ति खलु, तर्हि द्रौणि इति रूपं भवति। द्रौणि अत इञ् इति सूत्रेण इञ् प्रत्ययान्तशब्दः द्रोण इ आदिवृद्धि द्रौण इ द्रौणि इति। यस्य इति च एतत् सर्वं पूर्वतनप्रक्रिया, तदेव इदानीं वारं वारं वक्तव्यं नास्ति। यस्य इति च इति अकारलोपः भवति इत्यादिकं भवन्तः जानन्ति। तत्र पुनः द्रौणिः पर्वतस्य अपत्यमित्यर्थे पार्वतायनः इत्यपि शब्दः अस्ति, पार्वतीः इति शब्दः अस्ति। पुल्लिङ्गशब्दः पार्वतीः, तस्य स्त्रीलिङ्गे तु पार्वती इति भवति। पर्वतस्य अपत्यं गोत्रापत्यं, पर्वतस्य गोत्रापत्यं। पर्वतो नाम कस्यचित् नाम, पर्वतः ऋषिः। अत्र तु पर्वती पार्वती इति तत्र साक्षात् पर्वतस्य हिमालयपर्वत पार्वती इति नास्ति। अत्र कस्यचित् ऋषेः ऋषिनामानि सन्ति अत्र एतानि, परन्तु पर्वतशब्दादपि एवं भवति। फक् प्रत्ययः भवति चेत् पर्वत फ आयनादेशः आदिवृद्धि पार्वत आयन पार्वतायन यस्य इति चेत् भवति। तत्र इञ् प्रत्ययः भवति विकल्पे। इञ् प्रत्ययः भवति चेत् पर्वत इञ्, यकारस्य लोपः इ, पर्वत इ
आदिवृद्धि पार्वत इ यस्यति च इति अकारलोपः पार्वत इ पार्वती पार्वती सुप्रत्यय रुक्ते विसर्गे पार्वती जीवन्तस्य गोत्रापत्यं जीवन्तस्य गोत्रापत्यं जैवन्तायनः इति जीवन्त शब्दः जीवन्त इति शब्दः जीवन्त शब्दात् ठ जी इति अस्ति आदिवृद्धि भवति चेत् ईकारस्य जै जैवन्त जीवन्तस्य आदिवृद्धि जैवन्त ठ इत्यस्य आयनादेशः जैवन्त जैवन्त आयन यस्य चेत् अकारलोपः जैवन्तायन यदि तत्र फ प्रत्ययः नास्ति चेत् अत इञ् जैवन्तिः जैवन्तिः इति जैवन्तिः इति रूपं भवति अत्र महाभारते उक्तद्रोणः नास्ति एषः अनादिरिह द्रोणः इति उक्तं तदेव तत्र बालमनोरमायां वदति बालमनोरमायां तस्य तन कारणेन किञ्चित् यदि तत्र कस्यापि तत्र एवमस्ति पश्यतु मनोरमायां किमपि अस्ति तत्र अनादिरिति अश्वत्थाम्नः पितायो महाभारते कल्पादौ प्रसिद्धः तदपेक्षया अन्यः एव अयम् अनादिः द्रोणः इत्यर्थः अश्वत्थाम्नी इति द्रोणाचार्यस्य अनन्तरापत्यम् इत्युक्ते अनन्तरापत्यं द्रोणाचार्यस्य पुत्रः अनन्तरापत्यमिति सर्वदा पुत्रः इति ज्ञातव्यं द्रोणाचार्यस्य अनन्तरापत्ये अश्वत्थाम्यै द्रौणायन इति प्रयोगः इत्यर्थः द्रौणायनः इति तत्र प्रयोगः भवति तत्र द्रौणायनः इति प्रयोगः अस्ति इति तदिदं बाह्वादिभ्यस्य इति सूत्रे भाष्ये स्पष्टम् अयं विषयः भाष्ये विवृतमस्ति कथम् एवं रूपं जातमिति तदिदानीं वयं चर्चार्थं न स्वीकुर्मः भवन्तः जानन्तु तस्य द्रौणायनः इति न भवति तत्र नत्वं न भवति द्रौणायन इति भवति अश्वत्थामा अस्ति चेत् तस्मिन् विषये भाष्यमस्ति तत् यदा यदा वयम् अग्रे भाष्यं पठामः तदा पश्यामः इदानीम् अग्रिमसूत्रं तदेव अश्वत्थाम्नि अनन्तरे तु उपचारात् अश्वत्थाम्न्यः अनन्तरे अश्वत्थाम्नि अनन्तरे तु उपचारात् इति तत्र उपचारादेवं शब्दः भवति तत्र तस्मिन् विषये इदानीम् अहं चर्चां न करिष्यामि अहम् अग्रे गच्छामि अनृष्यानन्तर्ये भिदादिभ्यो अन्य इति सूत्रम् अनृष्यानन्तर्ये भिदादिभ्यो अन्य भिदादिगणः अस्ति भिदादिगणः अहं तदपि पुनः एकवारं स्मारयामि गणपाठः अपि यदि शक्यते चेत् तत्र स्थापयतु इति तत्र तस्यापि पुस्तके गणपाठः अस्ति चेत् येषाम् हस्ते पुस्तकं नास्ति तेषां लाभाय भवेत् इति एवं किञ्चित् एवं मम तत्रापि किञ्चित् मम निवेदनमस्ति भवतां पुरतः भिदादिभ्यः इति अस्ति तत्र भिदादिभ्यः अन्य इत्यत्र भिद उर्व कश्यप कुशिक भरद्वाज उपमन्यु किलात कन्तर्प विश्वानर एवं बहवः शब्दाः तत्रापि सन्ति भिदादिगणे भिद इति आरम्भः तस्य तर्हि भिद आरभ्य एवं तत्र बहवः शब्दाः तत्र सन्ति दीर्घः गणः तस्मिन् गणे ये शब्दाः भवन्ति तेभ्यः इत्यर्थः येभ्यः गोत्रे अर्थे अन्यप्रत्ययः भवति तदेव अनृष्यानन्तर्ये भिदादिभ्यः अन्य इति अनृषि आनन्तर्ये भिदादिभ्यः अन्य तस्यापत्यं तद्धिताः ज्ञाप्रतिपादिकात् इत्यादि अनुवर्तते अनृषि आनन्तर्ये भिदादिभ्यः अन्य तत्र किं किमस्ति अत्र गोत्रार्थे अन्यप्रत्ययः भवति कस्मात् ऋषि भिन्ने आनन्तर्ये अर्थे अर्थात् तत्र ऋषि वाचक अर्थः नास्ति तत्र ऋषि इतर आनन्तर्य शब्दस्य अर्थः तत्र अस्ति किम्
आनन्दर्य इति शब्दः अस्ति अनन्तरार्थे आनन्दर्य शब्दः अनन्तर इत्यर्थे आनन्दर्य इत्यर्थः ये तु अत्र अनृषयः अऋषयः इत्युक्ते ये ऋषवाचकशब्दाः न सन्ति अनृषयः सन्ति येभ्यः गोत्रे अऋषयः सन्ति पुत्रादयः तेभ्यः किं भवति अर्थात् येभ्यः अन्यगोत्रे अर्थद्वयं भवति तत्र येभ्यः अन्यगोत्रे विवक्षिते अन्यप्रत्ययः येभ्यः ऋषिवाचकशब्देभ्यः गोत्रार्थे अन्यप्रत्ययः अन्येभ्यः अपत्यार्थे अन्यप्रत्ययः इति भिदादिगणे द्विप्रकारकाः शब्दाः सन्ति भिदादिगणे केचन शब्दाः ऋषिवाचकाः केचन शब्दाः अनऋषिवाचकाः उभयमपि अस्ति अर्थात् तत्र ऋषि नामानि अपि सन्ति अन्यानि नामानि अपि सन्ति अनऋषिवाचकाः अपि सन्ति तर्हि ऋषिवाचकात् गोत्रार्थे अन्यप्रत्ययः भवति इत्युक्ते पौत्र गोत्रार्थः इत्युक्ते पौत्रप्रभृति अनन्तरम् अन्ये अनऋषिवाचकेभ्यः अर्थात् ये यानि नामानि ऋषिवाचकानि न सन्ति सामान्यनामानि भवन्ति तेभ्यः पुत्रार्थे अनन्तर्यार्थे अन्यप्रत्ययः भवति प्रत्ययः समानः प्रत्ययः तु अन्येव परन्तु अर्थः भिन्नः कस्मिन् कस्मिन् अर्थे भवति यदि ऋषिवाचकः अस्ति शब्दः यदि शब्दः ऋषिवाचकः अस्ति चेत् गोत्रार्थे यदि अनऋषि अनन्तरम् अनन्तर्यार्थे इत्युक्ते अपत्यार्थे साक्षात् पुत्रः अनन्तरः तस्मिन् अर्थे अन्यप्रत्ययः भवति इति भेदः ऋषि अनऋषि इति कैटेगरी द्वयं ऋषिवाचकशब्देभ्यः गोत्रार्थे अन्यप्रत्ययः अनऋषिवाचकेभ्यः आनन्तर्यार्थे अन्यप्रत्ययः इत्युक्ते अपत्यार्थे अन्यप्रत्ययः गोत्रार्थः नास्ति इति सूत्रस्य अर्थः आनन्तर्यम् इति शब्दः तत्र दत्तः आनन्तर्यम् इति शन्यप्रत्ययान्तः शब्दः शन्यप्रत्ययस्य तत्र पुनः अपत्यार्थः अस्ति शन्यप्रत्ययः इतः पूर्वमपि आगतमस्ति तर्हि शन्यप्रत्ययः तत्र किमपि अपत्यार्थं श्रावयति वा तथा अस्ति वा इति प्रश्नः परन्तु तथा नास्ति तत्र स्वार्थे शन्यप्रत्ययः अस्ति स्वार्थे अस्ति शन्यप्रत्ययः तदेव तत्र सूक्तं तत्र सूत्रे स्वार्थे शन्य इति अस्ति तत्र सूत्रे स्वार्थे शन्यप्रत्ययः इति अतः अयं प्रत्ययः शन्यप्रत्यये स्वार्थे शन्य इति उक्तं सूत्रे स्वार्थे शन्य तत्र शन्यप्रत्ययः स्वार्थे अस्ति तेन कारणेन तत्र आनन्तर्य तत्र तस्य भिन्नः अर्थः तु नास्ति इत्यर्थः तत्र पश्यतु किमस्ति सूत्रे स्वार्थे शन्य भिदस्य गोत्रापत्यं बैतः भितः इति ऋषिवाचकशब्दः अस्ति चेत् भिदस्य गोत्रापत्यम् इत्यर्थे तत्र कः शब्दः भवति बैतः इति शब्दः भवति अन्यप्रत्ययः भवति तत्र अन्यप्रत्ययः भवति तत्र पश्यतु भिद इति शब्दः भिदस्य गोत्रापत्यम् इति भिद इति शब्दात् अन्यप्रत्ययः भवति चेत् तत्र ञकारस्य इत् भवति आदिवृद्धि बैद आ यस्यति च इति अकारलोपः वैद इति भवति बैदः यदि भिद शब्दः ऋषिवाचकः नास्ति सामान्य कश्चन भिदः कोऽपि यः कोऽपि वा भवतु कश्चन सामान्यः ऋषि नास्ति तर्हि तत्र किं भवति तत्र तस्य तु किं तत्र तु बिदि इति रूपं भवति अत इञ् इति सूत्रेण तत्र किं भवति विधशब्दः तत्र सामान्यं भवति अनन्तरः इत्यर्थे ऋषिवाचक भिन्न शब्दात् तत्र वैदिः इति अर्थात् अत इञ् इति तत्र वैदिः इति रूपं भवति इति तादृश भेदः अस्ति अनन्तरो वैदिः इति तदनन्तरं
बाह्वादेः आकृतिगणत्वात् इञ् प्रत्ययः इत्यपि अस्ति तत्र माने तत्र इञ् प्रत्ययः बाह्वादेः आकृतिगणत्वात् इञ् प्रत्ययः अर्थात् बाह्वादिगणेपि अस्ति अयं शब्दः भवति इति तेनापि आकृतिगणत्वात् इञ् प्रत्ययः इति अस्तु यत्र पुत्रस्य अपत्यम् इत्यादि अर्थे पौत्रः इति शब्दः भवति तत्र तु पौत्रः तथा दौहित्रः इत्यत्र अन्यप्रत्ययः तत्र किं तत्र अपवादरूपेण तत्र अत्रापि अण्प्रत्ययः भवति पुत्रस्य अपत्यम् इत्यर्थे पौत्रः वस्तुतः तत्र अत इञ् भवितुम् अर्हति तत्र परन्तु तस्य बाधा अस्ति अनन्तरं तत्र अण् इत्यस्यापि बाधा अस्ति तत्र उभयमपि बाधित्वा तत्र किं भवति इञ् तत्र अनेन सूत्रेण अन्य प्रत्ययः भवति तत्र तस्यापत्यम् इति अण्णपि भवितुम् अर्हति पश्यतु तत्र तस्यापत्यम् इति अण्णपि भवितुम् अर्हति अण् भवति चेदपि पौत्रः इति रूपं भवति अण् प्रत्ययः भवति चेत् दौहित्रः इत्यपि पुत्रस्य अपत्यं पौत्रः दुहितुः अपत्यं दौहित्रः पुत्र्याः पुत्रः इत्यर्थः दौहित्रः उभयत्रापि वस्तुतः तत्र विषयः अस्ति एवं तत्र यदा यदा अण् प्रत्ययः अन्य प्रत्ययः उभयमपि समानम् अस्ति अर्थात् रूपे तु कोऽपि भेदः न भवति अण् भवति चेदपि आदिवृद्धिः भवति अन्य भवति चेदपि आदिवृद्धिः भवति पौत्रः इति अनन्तरं दौहित्रः इति अन्यप्रत्ययेपि पौत्रः भवति अण् प्रत्ययेपि पौत्रः भवति तर्हि पुनः अस्मिन् गणे योजयित्वा कः लाभः अत्र अन्यप्रत्ययं कृत्वा अन्यप्रत्ययं कृत्वा कः लाभः इत्युक्ते यदि तद् ञित् भवति चेत् तत्र अत्रापि स्वरनियमः तत्र किमस्ति अत्र स्वरेण किं भवति पुत्रस्य अपत्यम् अपत्यं दुहितुः अपत्यम् इति अणियोः अपवादः अन्य तत्र निनिन्नित्यादिर्नित्यम् इति एकं सूत्रम् अस्ति निनिन्नित्यादिर्नित्यम् इति एकं सूत्रम् निनित्यादिर्नित्यम् इति तद् सूत्रमस्ति तद् आद्युदात्तविधायकं सूत्रमस्ति यदा ञिप्रत्ययः भवति तत्र आद्युदात्तः भवति उदात्त निमित्तं तस्य प्रयोगः स्वरनिमित्तं तत्र अन्यप्रत्ययः कृतः अन्यथा अण्प्रत्ययः तस्यापत्यमिति अण्प्रत्ययेनापि एतत् कार्यं सिद्धं भवति स्म तथा न कृत्वा एवं तत् कृतमस्ति दौहित्रः इति तर्हि एवं पौत्रः अनन्तरं दौहित्रः इति शब्दद्वयं पौत्रः इति पुत्रस्य अपत्यम् इत्यत्र पुत्रशब्दात् अन्यप्रत्ययः आदिवृद्धि पौत्र यस्येति च इति अकारलोपः पौत्रः दुहितुः अपुत्रम् इति तत्र दुहितर् इति शब्दः दुहितृशब्दात् दुहितृ दौहित्र यणादेशः दुहितृ तत्र यस्येति च न भवति सर्वत्र यस्येति च करणीयं नास्ति अकार इकारः यत्र भवति तत्रैव भवति यस्येति च अत्र ऋकारान्तशब्दः दुहितृ तेन कारणेन तत्र आदिवृद्धि दौहितृ इको यणचीति यणादेशः दौहित्रः इति भवति इति अनृष्यानन्दर्ये भिदादिभ्यो अन्य इति सूत्रम् अग्रिमं सूत्रं गर्गादिभ्यो यञ् एतत् बहुवारम् उक्तं सूत्रम् एतत् पुनरपि वस्तुतः तद् औपचारिकरूपेण प्रकरणे अत्र आगतं परन्तु वयं बहुवारम् एतस्य सूत्रस्य चर्चां कृतवन्तः रूपमपि वयं दृष्टवन्तः तेन कारणेन तत्र अधिकविशिष्टव्याख्यानस्य आवश्यकता नास्ति गर्गादि अपि गणः अस्ति गर्गादिगणः द्रष्टव्यः गर्गादिगणः अपि दीर्घः गणः तद् भवन्तः अनन्तरं द्रष्टुं शक्नुवन्ति गर्गादिगणे पठितशब्देभ्यः गर्गादिगणे पठित तत्र एवमस्ति
तत्र बहवः शब्दाः सन्ति तत्र एकः शब्दद्वयं दत्तमस्ति अत्र तद्वयं पश्यामः गोत्रे इत्येव गर्गादिभ्यः गोत्रे अर्थे यञ् प्रत्ययः भवति गर्गादिभ्यः गर्गादिगण पठितशब्देभ्यः गर्गादिगणपठितशब्देभ्यः तत्र किं भवति यञ् प्रत्ययः भवति गार्ग्यः इति अस्ति गार्ग्यः इति तत्र अस्ति गर्गस्य अपत्यम् इत्यर्थे गोत्रापत्यम् इत्यर्थे गर्गशब्दात् यञ् प्रत्ययः ञकारस्य संज्ञालोपः तत्र आदिवृद्धिः गार्ग गार्ग इति भवति गार्ग इति भवति चेत् गार्गाय यस्य च इति अकारलोपः गार्गे इति भवति अग्रे अग्रे गच्छामः अग्रिमं रूपमस्ति किमस्ति अग्रिमं वात्स्यः इति तदपि आगतं भो तदपि भवन्तः जानन्ति वत्सस्य अपत्यम् इति गोत्रापत्यम् इति वात्स्यः इति तदपि भवन्तः दृष्टवन्तः अग्रे यञ्ञोश्च इति अग्रिमं सूत्रं यञ्ञोश्च यञ्ञोः च इति द्विपदं सूत्रम् अत्र लुक् विधायकं सूत्रमेतत् लुक् विधायकं सूत्रम् गोत्रे इति अनुवर्तते पूर्वसूत्रात् लुक् इति अनुवर्तते बहुषु तेनैव स्त्रियाम् इति पूर्वं कृतमस्ति तदपि अत्र अनुवर्तते बहुषु लुक् गोत्रे लुक् बहुषु तेनैव स्त्रियाम् इति तत्र तत्र एतस्य सूत्रं किञ्चित् भिन्नस्थाने अस्ति भवन्तः तदपि किञ्चित् अवलोकनं कुर्वन्तु अस्माकं प्रकरणं तु चतुर्थाध्यायस्य चलति प्रथमपादस्य सन्धिकार्यनिमित्तं तत्र विशेषनिमित्तम् अत्र आनीतं 2464 इति सूत्रं द्वितीयाध्यायस्य चतुर्थपादे इदं सूत्रं तत्र पुनः वयं तत्र यथा तद्राजस्य बहुषु तेनैव स्त्रियाम् इति सूत्रात् बहुषु तेनैव स्त्रियाम् इति तत्र अनुवर्तते न्यक्षत्रिय इत्यादि एकं सूत्रमस्ति तस्मात् सूत्रात् लुक् इति अनुवर्तते यस्कादिभ्यो गोत्रे इति गोत्रे च तत्सर्वम् अत्र मनोरमायां सर्वं दत्तमस्ति पश्यतु तत्र तद्राजस्य बहुषु तेनैव स्त्रियाम् इति सूत्रं तद्राजस्य इति वर्जम् अनुवर्तते इत्युक्ते बहुषु तेनैव स्त्रियाम् इति अनुवर्तते न्यक्षत्रिय इत्यतः लुक् इति यस्कादिभ्यो गोत्रे इत्यतः गोत्रे इति च अनुवर्तते इति गोत्रे यद् यञन्तम् अञन्तं च प्रत्ययग्रहणे तदन्तग्रहणं गोत्रे यद् यञन्तम् अञन्तं च तद् अवयवयोः एतयोः लुक् स्यात् अर्थात् कस्य कस्य लुक् भवति यञ् प्रत्ययस्य लुक् लोपः भवति अन्य प्रत्ययस्य अपि लुक् लोपः भवति कदा तत्कृते बहुत्वे अर्थात् यञन्त शब्दस्य बहुवचन विवक्षायां तस्य यञ् प्रत्ययस्य लुक् लोपः भवति अञन्त शब्दस्यापि बहुवचन विवक्षायां तस्यापि अन्य प्रत्ययस्य लोपः भवति एतत् वयं पूर्वम् अहम् उक्तवान् तद्भवन्तः अपि जानन्ति गार्ग्यः गार्ग्यौ गर्गाः इति रूपं भवति इति अहम् आरम्भदिनेषु एकवारम् अहम् उक्तवान् तत्र बहुवचने भेदः अस्ति यदा वात्स्यः वात्स्यौ वत्साः इति भवन्ति यदा वैदः इति शब्दः अस्ति तत्र अञन्तशब्दः वैदः वैदौ विदाः इति रूपं भवति एवं रूपाणि भवन्ति तत्र अर्थात् तत्कृते बहुत्वे यदा यञन्तस्य बहुत्वे यञ् प्रत्ययस्य लोपः भवति अञन्तशब्दस्य बहुवचन विवक्षायाम् अन्य प्रत्ययस्य लोपः भवति अयं नियमः स्त्रीलिङ्गविषये स्त्रीत्वविवक्षायां नास्ति न तु स्त्रियाम् इति उक्तं यत्र स्त्रीत्वविवक्षा भवति तत्र तु अयं विषयः तथा नास्ति
तत्र तत्कृते बहुत्वे इति अर्थात् यजन्त तत्कृते बहुत्वे इत्युक्ते यजन्त शब्दस्य यत्र बहुवचन विवक्षा भवति यत्र यजन्तं कृत्वा यज्ञ कृत्वा तस्य पुनः बहुवचन विवक्षायां तत्कृते बहुत्वे अनन्तरम् अन्यकृत शब्दस्य अनन्त शब्दस्य बहुत्वे इति तत्रैव भवति यदि यज्ञ भवितुं योग्यमस्ति इति कृत्वा न भवति यदा करोति यज्ञप्रत्ययः विधीयते यज्ञप्रत्ययान्तः भवति तदनन्तरं तत्र भवति यत्र यत्र यज्ञप्रत्ययान्तः तत्र नास्ति तत्र तत्कृतत्वं नास्ति तर्हि न भवति तस्य महत्त्वं भवेत् तत्र तत्रैव भवति तस्मात् शब्दात् भवति अन्यशब्दात् न भवति तत्र पश्यामः एकैकम् उदाहरणं वयं गर्गाः इति प्रथमम् उदाहरणं तत्र किमस्ति गार्ग्यः गर्गः इति शब्दः गर्गस्य गोत्रापत्यम् इत्यर्थे भवन्तः जानन्ति गर्गस्य गोत्रापत्यम् इति गार्ग्यः इति शब्दः यदि गार्ग्यशब्दः तावत्पर्यन्तं वयं जानीमः तावत्पर्यन्तं किमपि वक्तव्यं नास्ति तर्हि तत्र किं भवति गार्ग्यशब्दात् यदा प्रथमा बहुवचनप्रत्ययः भवति गार्ग्यपर्यन्तं भवन्तः जानन्ति गार्ग्यशब्दात् प्रथमा बहुवचनं जस् प्रत्ययः यदा जस् प्रत्ययः भवति इत्युक्ते बहुत्व विवक्षा भवति तत्र यदा बहुत्व विवक्षा भवति तत्र किं भवति गर्गस्य गोत्रापत्यानि पुमांसः इति बहुवचनं गर्गस्य गोत्रापत्यानि पुमांसः अर्थात् पुल्लिङ्गे पुमांसः इत्यर्थे गार्ग्यशब्दात् गार्ग्यशब्द तावत्पर्यन्तं भवन्तः जानन्ति तदिदानीं विवरणं न करणीयं गार्ग्य अधिकं जस् बहुवचनविवक्षा बहुवचनविवक्षा भवति इति कृत्वा तत्र किं भवति अनेन सूत्रेण किं भवति अनेन सूत्रेण यज्ञप्रत्ययस्य लुक् लोपः भवति तर्हि गार्ग्यशब्दात् यज्ञ इति भागस्य लोपः भवति यज्ञ भवति चेत् गच्छति चेत् स्वाभाविकं तत्र तत् निमित्तापाये नैमित्तिकस्यापि अपायः तर्हि आदिवृद्धिरपि गच्छति आदिवृद्धिरपि निवर्तते तर्हि निमित्तापाये नैमित्तिकस्यापि अपायः नित्त प्रत्ययः निर्गतः तेन कारणेन अत्र आदिवृद्धिरपि तेन किं भवति पुनः गर्ग जस् गर्ग जस् गर्ग अस् दीर्घः गर्गास सकारस्य रुत्ते विसर्गे गर्गाः यदा रामाः इव रामशब्दस्य प्रथमा बहुवचने यथा रामाः इव गर्गाः इति एवमेव वात्स्यः इति शब्दः वत्सस्य गोत्रापत्यम् इत्यर्थे वात्स्य इति शब्दः वात्स्य शब्दस्यापि एवं बहुवचनविवक्षायां वात्स्य जस् एवमेव तत्रापि यज्ञप्रत्ययस्य लोपः भवति आदिवृद्धिरपि निर्गच्छति तर्हि तत्र पुनः एवं भवति वात्स्य शब्दः वत्सशब्दः भवति तदनन्तरं वत्सशब्दात् जस् प्रत्यये वात्साः इति रूपं भवति बिदाः इति तत्र उक्तं बिदाः इति एतदर्थम् उक्तं तत्र अन्यप्रत्ययस्य उदाहरणम् उक्तं बिदादिभ्यो अन्य पूर्वम् उक्तम् अस्माभिः बैद इति शब्दः भवति बैद जस् बहुवचनविवक्षा बैद जस् बैदास् जकारस्य बैदास् इति रूपं भवति बैदास् सकारस्य रुत्ते विसर्गे बैदासः उर्व इति कश्चन ऋषिः उर्वः इति कश्चन ऋषिः तस्य गोत्रापत्यम् इत्यर्थे वस्तुतः और्व इति शब्दः अस्ति और्वाः इति और्वः इति अस्ति गोत्रापत्यम् और्वः अन्यप्रत्ययान्तः शब्दः यदा यदा बैदः इव और्वः इति अस्ति गोत्रापत्यं तर्हि और्व इत्यस्मात् जस् प्रत्यये तत्र अन्यप्रत्ययस्य लोपः भवति अन्यप्रत्ययस्य लोपः भवति चेत् आदिवृद्धिरपि निर्गच्छति तर्हि पुनः उर्व उर्व जस् उर्वास् इति भवति
आज करून घेऊ म्हणा. अग्रे दलप्रयोजनानि प्रतिपादयन्ति तत्कृते इति किम् इति प्रश्नः. तत्कृते इति किमर्थम्? अर्थात् तत्कृते विवक्षायाम् इति अन्यविवक्षायां न भवति. गोत्रशब्दस्य अनुवृत्तिः अस्ति तत्र. तेन कारणेन अत्र प्रियगार्ग्याः इति रूपमस्ति. प्रियगार्ग्याः इति तत्र तत्कृतत्वं नास्ति. इत्युक्ते कश्चन बहुव्रीहिसमासः. तस्य अन्यस्य गौणः अर्थात् अन्यपदार्थप्रधानः. तत्र गर्गस्य किमस्ति तत्र प्रियगार्ग्यः इत्यत्र प्रियगार्ग्यः इत्यस्य किं किं विग्रहवाक्यं भवति तत्र प्रियो गार्ग्यः येषाम् इति प्रियगार्ग्याः. प्रियः गार्ग्यः येषाम्. तत्र तत्कृतत्वं नास्ति. तत्र गौणमस्ति, गौणत्वमस्ति. प्रियः गार्ग्यः येषाम् इति प्रियगार्ग्याः इति. अर्थात् तत्र गार्ग्यशब्दस्य महत्त्वं तत्र नास्ति. तत्र बहुत्वविवक्षा नास्ति. तत्कृत अर्थात् गार्ग्यशब्दस्य यञ्प्रत्ययान्तस्य तत्र बहुवचनविवक्षा नास्ति. अत्र तु अन्येषां विवक्षा अस्ति. अर्थात् प्रियः गार्ग्यः यस्य अथवा प्रियः गार्ग्यः येषाम्. अर्थात जो कोई भी एक ग्रुप है वो गार्ग्य के फैंस एसोसिएशन है. वो प्रिय गार्ग्याः. प्रियः गार्ग्यः येषां. किं यदा वयं वदामः न फैंस इव ते एकगणः. तत्र ये जनाः सन्ति तेभ्यः सर्वेभ्यः गार्ग्यः प्रियः. तर्हि तेषां गणः प्रियगार्ग्याः. तर्हि तत्कृतम् अर्थात् गार्ग्यशब्दस्य बहुवचनविवक्षा अत्र नास्ति. तेन कारणेन अत्र किं न भवेत्? अत्र यज्ञप्रत्ययस्य लोपः न भवति. तदर्थमस्ति सूत्रे तत्कृते इति शब्दः. यदि तत्कृते इति शब्दः नास्ति चेत् यत्र यत्र गार्ग्यशब्दः भवति तत्र तत्र बहुवचने यज्ञप्रत्ययस्य लोपः भवितुम् अर्हति स्म. इदानीं तत्कृते इति पदस्य जलस्य योजनेन तद् न भवति. एक प्रियगार्ग्याः इति. स्त्रियां तु गार्ग्यः स्त्रियः. स्त्रियां तु गार्ग्यः स्त्रियः. तत्रापि एवमेवमस्ति. स्त्रियां स्त्रीलिङ्गविवक्षायां तु किं न भवति? स्त्रीलिङ्गविवक्षायां तु तत्रापि एवं तत्र लोपः नास्ति. अस्त्रियाम् इति कारणेन तत्र स्त्रियः इति अर्थेपि किं भवति? लुक् न भवति. तत्र गार्ग्यः. स्त्रियां तु गार्ग्यः स्त्रियः इति. गार्ग्यः इति अस्ति. गार्गी इति प्रयोगः अस्ति. तत्र गार्गी तस्य बहुवचने गार्ग्यः. तत्र तु स्त्रियः इति अस्ति. तत्र भिन्नविषयः. तत्रापि एतत् नास्ति स्त्रीलिङ्गे. तत्र स्त्रियः इति दृश्यते स भिन्नः विषयः. अनन्तरं तत्र पूर्वमेव तद् यज्ञप्रत्ययस्य बहुवचने अस्ति गोत्रापत्यमिति. तदनन्तरं पुनः किमस्ति? गोत्रे किम् इति अस्ति. गोत्रे किम्. गोत्रे किम् इत्यस्य किम् उदाहरणं प्रत्युदाहरणं दत्तं? द्वैप्याः इति उक्तं. तत्र द्वैप्याः इति गोत्रसंज्ञकता अस्ति इति कृत्वा यज्ञ तदा अन्यप्रत्ययस्य भवति. तत्र द्वैप्याः इति शब्दे यज्ञप्रत्ययः अस्ति, परन्तु सः यज्ञप्रत्ययः गोत्रार्थे नास्ति. तत्र यज्ञप्रत्ययः अस्ति तत्र भवः इत्यर्थे. अर्थात् द्वीपे द्वीपे भवाः इति द्वैप्याः. द्वीपे भवाः इति द्वैप्याः, न तु द्वीपस्य गोत्रे जाताः इति. अत्र गोत्रार्थः नास्ति. यत्र गोत्रार्थे प्रयोगः भवति तत्रैव यज्ञलोपः भवति बहुवचने. यत्र गोत्रार्थत्वं नास्ति तत्र यज्ञप्रत्ययस्य लोपः न भवेत् इति कृत्वा आचार्यः तत्र गोत्रे इति शब्दं कृतवान्. तत्र पश्यतु, द्वीपे भवाः इति द्वैप्याः. तत्र गोत्रार्थः नास्ति. गोत्रार्थः नास्ति इति कृत्वा तत्र एवम्. अनन्तरम् उत्साह. उत्साह इत्यत्र उत्से भवाः. तद् किमपि उत्साह इति किमपि अस्ति.
उत्सेभवाः इति उत्साहः तत्रापि अन्यप्रत्ययान्तः शब्दः परन्तु अन्यप्रत्ययस्य लोपः न भवति तत्रापि भवार्थे अस्ति न तु गोत्रार्थे अस्ति गोत्रं नाम अत्र प्रवराध्याय प्रसिद्धमिह गोत्रम् प्रवराध्याय प्रसिद्धमिह गोत्रम् इति गोत्रशब्दस्य तत्र विशेषः अस्ति तत्र केचन गणः अस्ति ऋषीणां तद् प्रवराध्याये उक्तमस्ति तत्र प्रसिद्धः भार्गवादयः तत्र पश्यतु मनोरमायाम् अस्ति तस्मिन् विषये किञ्चित् विवरणं पश्यतु प्रवरेति कश्यपो अत्रिः भरद्वाजः विश्वामित्र अथ गौतमः जमदग्निः वसिष्ठश्च सप्तैते ऋषयः स्मृताः तेषां यदपत्यं तद्गोत्रमित्याचक्षते इति बोधायनीयादि प्रवराध्याय प्रसिद्धाः भार्गवादयः एव इह गोत्रत्वेन विवक्षिताः बोधायनीयादि प्रवराध्याय प्रसिद्धाः इति तत्र बोधायनादि ग्रन्थाः भवन्ति बोधायनीयादि प्रवराध्याय प्रसिद्धाः भार्गवादयः अत्र ऋषित्वेन गोत्रत्वेन विवक्षिताः तर्हि तत्र इति तत्र ऋषि गोत्रस्य वैशिष्ट्यम् एतदस्ति कश्यपोऽत्रिर्भरद्वाजो विश्वामित्रोऽथ गौतम जमदग्निर्वसिष्ठश्च सप्तैते ऋषयः स्मृताः तेषां यदपत्यं कैयटेन लौकिकस्य गोत्रस्य ग्रहणमिति भाष्यमुपादाय तथैव व्याख्यातत्वादिति भावः एवं च पौत्राः दौहित्राः इत्यादौ पौत्रदौहित्रयोः तथाविध गोत्रवाचित्वाभावात् न लुक् इति स्थितं तर्हि पौत्रशब्दे अपि अन्यस्ति दौहित्रशब्देपि अन्यस्ति परन्तु ततः लुक् लोपः न भवति किमर्थं न भवति तत्र गोत्रार्थत्वं नास्ति इति कारणेन एते ऋषिवाचकशब्दाः पूर्वोक्तं प्रवराध्याये यदुक्तं तेभ्यः एव गोत्रवाचकत्वमस्ति अन्येभ्यः गोत्रवाचकत्वं नास्ति गोत्रवाचकत्वं नास्ति इति कृत्वा अत्र किमस्ति एतस्मिन् उदाहरणे अरे क्षम्यताम् यत्र पश्यतु प्रवराध्याय प्रसिद्धमिह गोत्रं गोत्रस्य विवरणमस्ति एते ऋषिवाचकाः एतेभ्यः जाताः तद्गोत्रं तेन इह न कुत्र पौत्राः दौहित्राः इत्यत्र किं नास्ति अन्यः लुक् लोपः नास्ति कारणमत्र गोत्रार्थ तत्र प्रवराध्याय पठित तत्र न अन्तर्भवति एतत् पौत्रः वा पुत्रः दौहित्रः वा तेन अन्यलोपः अत्र न भवति इदानीं वयम् अत्र तिष्ठामः इदानीं वयम् अत्र समापयामः इदानीं समयः अपि जातः इदानीं मम अन्यकार्याणि अपि सन्ति भवान् निरञ्जन भवान् रेकार्ड् आफ् करोतु